ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ चतुर्थं दशकम्। अष्टाङ्गयोगवर्णनम्, योगसिद्धिवर्णनम् च। कल्यता मम कुरुष्व तावती, कल्यते भवतुपासनय्यया। स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम्। ब्रह्मचर्य दृढदाधिभिर्यमैराप्लवाधिनियमैश्च पाविता कुर्महे दृढममी सुखासनम् पङ्कजाद्यमपि वा भवत्पराः। तारमन्तरनुचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः। इन्द्रियाणि विषयादथापहृत्या स्महे भवतुपासनोन्मुखाः। अस्फुटे वपुषि ते प्रयत्नतः धारयेम दिशणा मुहुर्मुहुः। तेन भक्तिरसमन्तरादृताम् उद्वमे अन्तरादृताम् उद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावशात्। आश्रमम् मनसि चिन्तयामहे निरतास्त्वदाश्रयाः। ध्यायताम् सकलमूर्तिमीं दृशीम् उन्मिषन् मधुरता हृदात्मनाम्। सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि तेव भासते। तत्स तत्समास्वदनरूपिणीं स्थितिम् त्वत्समाधिमयि विश्वनायक। आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम्। इत्थमभ्यसन निर्बलोलसत्त्वत्परात्मसुखकल्पितोत्सवाः। मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदाधिवत्। त्वत्समाधिविजयेतु यः पुनर्मंशु मोक्षरसिकः क्रमेण वा। योगवश्यमनिलं षडाश्रयेरुन्नयत्यजौ सुषुम्नया शनैः। लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रह। ऊर्ध्वलोककुतुकीतुमूर्धतस्तान्द्रमेव करणैर्निरीयते। अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते। आस्थितोत्तमहरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते। ईयते भवतु पाश्रयस्तदा वेधसः पदमथः पुरैव वा। तत्र वा तव पदेऽथवा वसन् प्राकृत प्रलयप्येति मुक्तताम्। स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा। तस्य च क्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृती। तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो। अर्चिरादिगतिमीदृशीं वृजन् विच्युतिन्न भजते जगत्पते। सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमलिनेश पाहि माम्। इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनम् चेति चतुर्थं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चमं दशकम् विराट् पुरुषोत्पत्तिवर्णनम्। व्यक्ताव्यक्तमिदन्न किञ्चित् भवत् प्राक् प्राकृत
प्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तदामृतं च समभूत्ना नो न रात्रिस्थितिः तत्रैकस्त्वमशिष्यताखिलपरानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यविभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठता नो चेत् किं गगनप्रसूनसदृशां भूयो भवत्सम्भवः एवं च विपरार्धकालविगता वीक्षांसि सृक्षात्मिका विभ्राणे त्वयि चुक्षुपे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य तस्या सहायक्रिया माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संजोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसो महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधक चक्रेऽस्मिन् बोधकल्पबोध चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविदितामासाद्यत वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाशश्विनः वह्नीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणविभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाव्योम ततः ससर्जित विभो स्पर्शं ततो मारुतम् तस्माद्रूपमतो महोत्थम च रसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनाद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्ततेन्द्रियगणा देवाश्च जाताः पृथक् दोषे कुर्भुवनाण्ड निर्मितविधौ देवैरमीभिस्तदा त्वन्नानाविदुसूक्तभिर्नुतगुणस्तत्त्वान्यमून्या विशन् चेष्टाशक्तिर्मुदीर्यतानि घटयन् हैरण्यमण्डं व्यथाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समा निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ
विराडाह्वयम् साहस्रैः करपादमूर्ध्वनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम षष्ठं दशकं समात्मं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते। अथ षष्ठं दशकं विराट् देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्वदेशमपि देवरसातलन्ते गुल्फत्वयि खलु मधात्तलमद्भुतात्मन् जङ्गे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलवितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्ये निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्ध छन्दांसि केशव घनस्तव केशपाशाः उल्लासि चिल्लियुगळन् द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्ष मोक्षः कर्णो दिशोष्विगुलन् तव नासिके द्वे लोभद्रपे च भगवन्नथरोत्तरोष्टौ तारागणश्च दशनाश्चमनश्च द्रंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुकरन्ध्रमग्नि देवाबुजास्तनयुगन्तव धर्मदेवः पृष्ठन् त्वधर्म इह देव मनःसुधांशु अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिसमुद्रनिवहावसनं तु सन्देशेष प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पथयो नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनं तु कालः विप्रादिवर्णभवनवदनाब्जबाहुचारूरुयुग्मचरणं करुणां बुधे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाट्यः सरित्समुदयस्तरवश्चरोम जीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मबाजा कर्मावसाने स्मरणीयमाहुः तस्यान्तरात्मवपुषे वितलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट् देहस्य जगदत्वात्मवर्णनं नाम षष्ठं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकार विकसन्नानासि सृक्षारसः
सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्पनवाप्य विश्वविषयं चिन्ताकुलस्थस्थिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसी वाणीमेनमशुश्रव श्रुतिसुखां कुर्वंस्तप प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौवर्षसहस्रमात तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसात्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामा वदादत्विषः नानाभूषणरत्नदीपितदिशो राजत् विमानालयाः भक्तिप्राप्त तथा विदोन्नतपदा दिव्या दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् वधूर्जनैरभिवृता विद्युल्लतात्युल्लया विश्वोन्मादनहृत्य गात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवौ तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाद्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पति प्राकृति श्रीवत्साङ्गितमात श्रीवत्साङ्कितमात कौस्तुभमणिच्छायारुणं कारणं विश्वेशान्तव रूपमैक्षितविदस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन्दिशा आवृण्वानमुदारमन्दहसि तस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुतुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भ्रत सम्भ्रमः कमलभूत्वत्पादोरुहे हर्षावेश विशौवदो निपतित प्रीत्या कृतार्थि प्रभवन् जानास्येव मनीषितं मम विभो ज्ञानन्त तदा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रतमथ आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तकूटः स्वयं सृष्टौ तं समुदैर्य यः स भगवन्नुल्लासयोलाङ्गताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं नाम वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरु भगवन्नमस्ते नारायणाखिलगुरु भगवन्नमस्ते।